शुक्लाम्बरधरं विष्णुं विष्णुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। नूतनजलधररुचये गोपवधूटीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीर्भस्य बीजाय चूडामणिकृतविधुर्बलजीकृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः लक्ष्मीपादयुगं प्रणम्य पितरं श्रीबालकृष्णाभिधं भारद्वाजकुलाम्बुधौ विधुमिव श्रीगौरवास्यां भुजाज्ञात्वा शेषमतं मितेन वचसामिच्छिद्धां धूतावलीगूढार्थां स्तनुते यथामति महादेवः परेषां मुदे। वक्तुरिच्छादु तात्पर्यं परिकीर्तितम्। वक्तुरिच्छेति घटमानयेत्यादौ कर्मत्वविशेष्यक आधेयता संसर्गक घटप्रकारक प्रतीतीच्छा वक्तुः तात्पर्यम्। तादृश इच्छया उच्चरितम् इदं वाक्यम् इत्याकारकं श्रोतुः तात्पर्यज्ञानं शाब्दबोधे कारणम्। नाम वक्तुः य इच्छा तत् तात्पर्यं, तस्य ज्ञानं कस्य अपेक्षते? श्रोतुरपेक्षते। यस्य शाब्दबोधः तस्य तात्पर्यज्ञानम् अपेक्षते। तात्पर्यं परं वक्तुर्भवति। वक्तुः एव चेत् शाब्दबोधः तर्हि स्वयं भवति, किन्तु बहुधा कथं भवति इत्युक्तौ वक्ता अन्यः श्रोता च अन्यः, श्रोतुः शाब्दबोधः। तर्हि वक्तुः यत् तात्पर्यं तत् श्रोत्रा ज्ञायेत इति तत्र अपेक्षितम्। तत्र युक्तिवाह सैन्धवेत्यादि सैन्धवमानयेत्यादौ क्वचिदश्वस्य क्वचिल्लवणस्य बोधः इति न स्यात्। आदिना श्वेतो धावति इत्यादि परिग्रहः। नाम सैन्धवमानय इतिवत् श्वेतो धावति। तर्हि श्वेतशब्देन किं तत्र अभिप्रेतं? श्वेतकुक्कुटः इति वा, कुक्कुरः इति वा, अथवा श्वेतः कश्चन पदार्थः गच्छति इति वा, द्रव्यं यत्किञ्चित् भवितुमर्हति। श्वेतो अश्वः वा, तत्सर्वं वक्तुः तात्पर्यानुरोधेन तद् ज्ञायते। तत्र कदाचित् श्वेतगुणविशिष्टस्य कदाचित् कुक्कुरादेर्बोधः बोधस्य तात्पर्यज्ञाननियम्यत्वात् क्वचिल्लवणस्य क्वचिद् उभयोरपि इत्यपि बोध्यं। नाम क्वचिल्लवणस्य क्वचिद् अश्वस्य क्वचिद् उभयोः, अश्वलवणयोरुभयोरपि सैन्धवशब्दात् बोधः स्यात् इति न स्यात्, इति नियमो न स्यात् इत्यर्थः। इदमुपलक्षणम्। तात्पर्य संशये व्यतिरेक निश्चये वा शाब्दबोध अनुदयात् शाब्दबोधे तात्पर्यज्ञानं कारणम्। किं भवति? तात्पर्यस्य संदेहे सति वा तात्पर्य व्यतिरेक निश्चये वा तात्पर्य व्यतिरेक निश्चये वा तत्र सति शाब्दबोधो न जायते। यदि तात्पर्य किम् इदं पदम् अस्मिन् अर्थे वा अस्मिन् अर्थे वा इति यदि संशयः भवति तर्हि शाब्दबोधो न भवति। यदि इदं पदम् अस्मिन् तात्पर्ये न प्रयुक्तम् इति विपरीतनिश्चयः भवति चेदपि शाब्दबोधो न भवति। अतः तात्पर्यज्ञानं कारणं। तत्र नियमः कः इत्युक्तौ यत् संशये इत्यादि व्याप्तेरित्यपि बोध्यं। यत् संशये नाम यत् संशयव्यतिरेकनिश्चयौ यदुत्पत्तिप्रतिबन्धकौ तन्निश्चयः तद्धेतुः। किं? यत् संशयव्यतिरेकनिश्चयौ यदुत्पत्तिप्रतिबन्धकौ तन्निश्चयः तद्धेतुः इति व्याप्तिः। नाम तात्पर्य संशय तात्पर्य व्यतिरेक निश्चयौ च शाब्दबोध प्रतिबंधकौ इत्यतः शाब्दबोधे तन्निश्चयः तात्पर्य निश्चयः कारणं भवति। व्याप्ति संदेहे सति वा व्याप्ति व्यतिरेक निश्चये सति वा अनुमितिर्न भवति इत्यतः व्याप्ति निश्चयः तत्र कारणम् इति वत्। एवमेव प्रकरणादिवशात् इत्युक्तम्। न च तात्पर्यग्राहकानां प्रकरणादीनां शाब्दबोधे कारणत्वम् अस्ति इति वाच्यम्। तर्हि तात्पर्यग्राहकं किं? तात्पर्यं भवतु, तात्पर्यं किं नियमयति इत्युक्तौ प्रकरणादिकं नियमयति। यथा भोजनप्रकरणे सैन्धवशब्दः प्रयुक्तश्चेत् लवणमिति, लवणे तात्पर्यनिश्चायकं किं तत्र? भोजनादिप्रकरणं। तर्हि तद्विना नाम प्रकरणादिकं विना तात्पर्यस्य निश्चयः न सम्भवति चेत् तर्हि प्रकरणस्य एव कारणत्वं भवतु। किमर्थं नाम तात्पर्यनिर्णायकस्य एव कारणत्वं भवतु। किमर्थं तात्पर्यस्य पुनः कारणं कल्प्यते? तर्हि प्रकरणादिकमेव भवतु इति। आदिना संयोग वियोग साहचर्यादीनां परिग्रहः। नाम संयोगः वियोगः साहचर्यम् इति। किं नाम तत् इत्यतः उच्यते। संयोगः नाम सान्निध्यं, वियोगः नाम दूरत्वं, साहचर्यं नाम एकदेशवृत्तित्वं। संयोगः कथं?
घटः अपसरणीयः इत्युक्तौ समीपस्थ घटे तात्पर्यग्रहः। घटः अपसरणीयः इति उच्यते। कः घटः? देशान्तरस्थो घटो वा? अयं घटः इति न किमपि उक्तवान्, घटः अपसरणीयः इति। कुत्र अस्ति घटः इति पश्यामः। तर्हि सान्निध्यवशात् अयं घटः अपसरणीयो वा इति भवति। एवमेव घटमात्रमानय इत्युक्तौ दूरस्थे, नाम तत्र घटपटादिकमस्ति, तत्र उच्यते घटमात्रमानय। घटस्तु समीपे नास्ति, दूरे अस्ति, तर्हि तत्र वियोगः, तत्र दूरं यदस्ति तदपि प्रकरण तात्पर्यग्राहकम्। घटं पटञ्चानय इत्युक्तौ घटपट उभयोः एकदेशवृत्तित्वं। घटं पटञ्चानय इत्युक्तौ अत्र घटः तत्र पटः अस्ति चेत् घटपटौ आनीयताम् इति नोच्यते। घटं पटञ्चानय इत्युक्तौ तर्हि तौ द्वौ कथं भवति बुद्धौ? तौ द्वौ एकदेशवृत्तिनौ, तद्वयं स्वीकृत्य आगन्तव्यम् इति भवति। तर्हि तत्र एकदेशवृत्तित्वं यदस्ति तदपि तात्पर्यनियामकं भवति, नाम प्रकरणवत् इति। प्रकरणादीनां क्लुप्तनियतपूर्ववृत्ति ताकत्वेन अनन्यथा सिद्धत्वम् अत्र कल्पने लाघवादिति भावः। तर्हि भवतु, तर्हि प्रकरणादीनामेव शाब्दबोधजनकत्वं भवतु। अन्यथा सिद्धत्वमपि तेषां नास्ति। अनन्यथा सिद्धनियतपूर्ववृत्तित्वात् तेषामेव कारणत्वं भवतु, तात्पर्यज्ञानस्य मास्तु इति चेत् किमुच्यते? अननुगमात्। तेषाम् अनुगमकं रूपं किमपि नास्ति। सर्वेषां यदि कारणत्वं यदि कल्प्यते, प्रकरण संयोग वियोग एकदेशस्य यदि ग्रहणं साहचर्यादीनां ग्रहणं यदि कल्प्यते, तर्हि किं भवति? एकसत्त्वेपि नाम कारणाभावेपि, संयोगरूपकारणाभावेपि कदाचित् भवति वियोगस्थले, एवमेव भवति। तर्हि सर्वेषां कारणत्वं न कल्पयितुं शक्यते, तर्हि व्यभिचारः स्यात्। कारणाभावेपि कार्योत्पत्त्यात् व्यभिचारः स्यात्। तर्हि तद्वारणार्थं किं कल्पनीयं? तत्तदव्यवहितोत्तरत्वं कार्यतावच्छेदकोटौ निवेशनीयं। नाम संयोगाव्यवहितोत्तरशाब्दबोधे संयोगस्य कारणत्वं, वियोगाव्यवहितोत्तरशाब्दबोधे वियोगस्य इति व्यभिचारवारणार्थं तथा निवेशः। तर्हि किं भवति? कार्यतावच्छेदकला गौरवं खलु। सर्वत्र तत्तत् कारणाव्यवहितोत्तरत्वं निवेश्यते चेत् तर्हि तद् अत्यन्तं गुरुभूतं स्यात्, तदेव उच्यते। तथा च परस्परजन्यशाब्दबोधे परस्परव्यभिचारेण न हेतुत्वसम्भवः इति। यदि अधः दत्तं पश्यतु, तत्तदव्यवहितोत्तरस्य तत्तत्कार्यतावच्छेदको कोटो निवेशेन व्यभिचारवारणे तु अतिगुरुभूत अनेक कार्यकारणभावापत्तिः। तर्हि व्यभिचारवारणार्थं नाम एकमेव कार्यं प्रति बहूनि कारणानि वर्तन्ते चेत्, अनियतानि कारणानि वर्तन्ते चेत् व्यभिचारः स्यात्। तर्हि तद्वारणार्थं किं क्रियते? तत्तत् कारणाव्यवहितोत्तरत्वं तत्तत् कार्ये निवेश्यते। तर्हि किं भवति? कार्यतावच्छेदकं गुरुभूतं भवति। तर्हि तदपेक्षया नाम शाब्दबोधत्वावच्छिन्नं प्रति एकं किं कारणं स्यात् इत्युक्तौ तात्पर्यज्ञानं कारणम् इत्येव सुलभं प्रकरणादिकम् अपेक्षया। इत्थञ्च नाम इत्थञ्च वेदस्थले वेदस्थलेऽपि तात्पर्यज्ञानम् ईश्वरः कल्प्यते, नाम ईश्वरस्य तात्पर्यज्ञानं तत्र कारणम्। इत्थञ्च नाम शाब्दबोधत्वावच्छिन्नं प्रति तात्पर्यज्ञानस्य हेतुत्वे चेत्यर्थः। एवमग्रेपि जातं वा? न च तत्र अध्यापकतात्पर्यज्ञानं कारणमिति वाच्यं। किमर्थम् ईश्वरतात्पर्यज्ञानं वेदस्थले अध्यापकस्य तात्पर्यज्ञानं भवतु? वक्ता अस्ति खलु तत्र। अध्यापकस्य तात्पर्यज्ञानात् भवति चेत् सर्गादौ अध्यापकस्य अभावात्। न च प्रलयः एव नास्ति, कुत्र सर्गादिः इति वाच्यं। प्रलयः एव नास्ति, तर्हि सर्गः कुतः? सः अध्यापकस्य एव भवतु इति चेत् तत्र प्रलयस्य आगमेषु प्रतिपाद्यत्वात् इत्युक्तम्। प्रलयस्य इत्यस्य अर्थः वर्ण्यते। प्रलयस्य नाम किं? कार्यद्रव्य अनधिकरण कार्याधिकरण कालविशेषात्मक खण्डप्रलयस्य इत्यर्थः। नाम अवान्तरप्रलयः। अवान्तरप्रलयः नाम किमस्ति? सर्वकार्यद्रव्यनाशः खलु। तर्हि कार्यद्रव्य अनधिकरणः यः कार्याधिकरणकालविशेषः। कार्यं किं तत्र अवशिष्टं? परमाणुषु विद्यमानगुणाः, पाकजगुणाः। तर्हि कार्यद्रव्य अनधिकरणः कार्यविशेषाधिकरणः यः कालविशेषः सः अवान्तरप्रलयः। तादृशप्रलयस्य इत्यभिप्रायः आगमेषु प्रतिपाद्यत्वात्। कथं? नाहो किं? न अहः न रात्रिर्न नभो न भूमिर्नासीत्तमो ज्योतिरभून् न चान्यत्। इदं नासदीयसूक्ते अस्ति, न किञ्चिदस्ति इति प्रलयस्य तत्र अभिवर्णनं ज्ञायते।
अतः प्रलय एव मास्तु इति वक्तुं नैव शक्यते। अतः सर्गादौ अध्यापकस्य असम्भवात् तत्र अध्यापकतात्पर्यज्ञानं वेदस्थले कारणमिति वक्तुं न शक्यते। अतः तत्र कस्य कारणत्वं वक्तव्यम्, ईश्वरस्य एव कारणत्वं, तत्र ईश्वरतात्पर्यज्ञानमेव तत्र कारणम् इति वक्तव्यम्। शुकवाक्ये तर्हि इत्थञ्च शुकवाक्ये अपि ईश्वरतात्पर्यज्ञानमेव कारणम्। किमर्थं शुकवाक्ये ईश्वरज्ञानं? शुकस्य तात्पर्यमिति किमपि नास्ति। शुकः किं करोति? अनुवदति, केवलं शब्दस्य अपलापं करोति। तर्हि तत्र द्विविधं भवितुं, संवादि विसंवादि शाब्दबोधः। संवादि शाब्दबोधः नाम परमात्मकः, यदि विसंवादि शाब्दबोधः नाम भ्रमात्मकः शाब्दबोधः भवति चेत् तत्र शुकस्य यः ट्रैनर् भवति सः खलु इदम् अभ्यासं कारयति, तस्य वशात् तत् तथा वदति। अतः तत्र तु विसंवादी शाब्दबोधे तावत् ईश्वरस्य तात्पर्यज्ञानं कारणमिति न भवति, तत्र वक्तुः तात्पर्यज्ञानम् इत्येव वक्तव्यम् इति। शुकवाक्ये संवादिशुकजन्य शाब्दो तदुच्यते संवादिशुकजन्यवाक्यबोधे इत्यर्थः। शिक्षयितुरेव, यत्र तु विसंवादि शाब्दबोधः तत्र शिक्षयितुरेव तात्पर्यज्ञानं कारणम्। ईश्वरेच्छायां विसंवादित्व असम्भवादिति भावः। अन्येत्विति, अन्ये तु नानार्थादौ क्वचिदेव तात्पर्यज्ञानं कारणं, न तु सर्वत्र शाब्दबोधे सामान्ये किं तात्पर्यज्ञानं कारणं, किन्तु यत्र नानार्थक शब्दस्य प्रयोगः तत्रैव वाक्यार्थस्य अथवा शब्दार्थस्य निर्णयार्थं तात्पर्यज्ञानम् अपेक्षते। यथा सैन्धवादिस्थले रामः घटः इत्यादि स्थलेषु तात्पर्यज्ञानस्य का अपेक्षा इति तेषाम् अभिप्रायः। क्वचिदित्यस्य विवरणं नानार्थादाविति गृहीतनानार्थवृत्तिकादौ इत्यर्थः। गृहीतनानार्थकवृत्तिकं किं? गृहीतनानार्थकवृत्तिकं, नानार्थवृत्तिकं नाम किं भवति? तत् पदं नानावृत्तिकं यत् नाम गृहीतं नाम निश्चितं यत् नानार्थवृत्तिकं यत् पदं तत् स्थले इत्यर्थः। सिंहादि सैन्धवादि तेन गृहीत नानाशक्तिकस्य नानार्थशक्तिकस्य गृहीत नानार्थलाक्षणिकस्य च लाक्षणिकस्य गृहीत विभिन्नार्थशक्तिकलाक्षणिकस्य च संग्रहः। नाम सर्वेषां शक्तिलक्षणा अन्यतरत् इति अभिप्रायः। आदिना एकार्थगृहीतलक्षकस्य संग्रहः सर्वत्र इति। तथा च शुकवाक्ये विनय वेदे तु अनादि मीमांसा परिशोधित तर्कैः अर्थावधारणं। तर्हि वेदे कथं शाब्दबोधः? यदि सर्वत्र तात्पर्यज्ञानं न कारणं चेत् तर्हि वेदे कथं शाब्दबोधः? ईश्वरस्य इति वक्तुम् इदानीं न शक्यते। तर्हि तत्र उच्यते अनादि मीमांसा परिशोधितं। पूर्वमीमांसायाः किं कार्यं? वेदवाक्यानां तात्पर्यनिर्णयः एव खलु कार्यं। तर्हि तेनैव तादृशन्यायेनैव तत्र शाब्दबोधो जायते इति कृत्वा ईश्वरस्य तात्पर्यज्ञानं ते कल्पनीयमिति अपेक्षा नास्ति। तर्हि सहकृतेति तर्कः अनुमानम् आहुः इत्यस्वरसोद्भावनम् इत्याहुः इत्युक्तम्। आहुरित्यनेन अस्वरसं किं? तद्बीजं तु गृहीतनानार्थवृत्तिकपदजन्य अनुभवत्वाप अपेक्षया लाघवेन पदजन्य अनुभवत्वस्यैव तात्पर्यज्ञानजन्यतावच्छेदकत्वम् उचितम् इत्यन्यत्र अधिकरणम् अधिकमनुसन्धेयम्। नाम पदजन्य किं गृहीतनानावृत्तिकपदजन्य अनुभवत्वम् इति कार्यत्वं वक्तव्यं तत्र। तदपेक्षया सर्वत्र पदजन्य शाब्दबोधस्थले पदज्ञानजन्य शाब्दबोधत्वावच्छिन्नं प्रततात्पर्यज्ञानस्य इति उच्यते चेत् लघुभूतं। गृहीतनानावृत्तिकपदजन्य शाब्दबोधत्वावच्छिन्नं प्रति तात्पर्यज्ञानस्य हेतुत्वम् इति तात्पर्यज्ञानस्य कारणत्वकल्पनापेक्षया कार्यतावच्छेदककोटो गृहीतनानावृत्तिकत्व अनुपादानप्रयुक्तलाघवमस्ति। अतः पदजन्य शाब्दबोधत्वावच्छिन्नं प्रति तात्पर्यज्ञानस्य कारणत्वम् इति सुस्थं भवति इत्यतः अन्येत्वित्यादिना उक्तः उक्ते पक्षे तथा स्वारस्यं नास्ति। इति श्री विश्वनाथ पंचानन भट्टाचार्य विरचितायां सिद्धान्तमुक्तावल्यां शुद्धखण्डः। इति श्रीमद् भारद्वाज कुलाम्बुधि पूर्णचन्द्र बालकृष्ण भट्टात्मज महादेव भट्टारब्धे तत्पुत्र दिनकर भट्ट प्रपूरिते मुक्तावली प्रकाशे शब्द परिच्छेदाख्य षष्ठः परिच्छेदः।